तत्र अजामेकाम् इत्यस्याः अकार्यत्वप्रतीतेः अजामेकाम् लोहितशुक्लकृष्णाम् बह्वीं प्रजाः जनयन्तीं स्वरूपाः इति वदति बह्वीः प्रजाः जनयन्तीं स्वरूपाः इति नाम कारणरूप अजा उच्यते इत्यर्थः नाम कार्यरूप जगतः उपपादनं नास्ति इत्यभिप्रायः एवञ्च अतः स्पष्टयति अजामेकामिति कार्यं जगति न वदति कारणमेव वदति कारणं तु प्रधानं भूतसूक्ष्मम् अतः अजामेकामिति बहूनां प्रजानां स्वातन्त्र्येण कारणत्वं बह्वीः प्रजाः जनयन्तीं स्वरूपाः इति वदति तत्र अन्यस्य कस्यापि सहकारं सहयोगं वा उपादाय सा जनयति इत्येवं रूपेणापि नोक्तम् कार्यत्वम् अकार्यत्वम् उच्यते एवञ्च कारणस्वरूपम् उच्यते अतः कारणस्वरूपरूपेण बहूनां स्वतन्त्ररूपेण सृष्टिकारणत्वेन रूपेण उपपादनात् सा तन्त्रोक्ता अजा प्रकृतिः एव अन्याधीना चेत् भगवदन्तर्यामित्वेन रूपेण वा अन्यद्रूपेण वा उपपादितं चेत् तदानीं वक्तुं शक्यते परमात्मात्मक अजा इति वा अन्याधीनत्वेन रूपेण भगवन्तम् ईश्वरं सहयोगरूपेण उपादाय सा सृजति इत्येवं रूपेण यदि कदाचित् उक्तं स्यात् तदानीं सा अजा तन्त्रोक्ता अजा न अपि तु वेदान्तोदिता अजा इति वक्तुं शक्यते अत्र तु एवं नास्ति बह्वीनां प्रजानां स्वतन्त्ररूपेण कारणत्वस्य उपपादनात् तादृशस्वतन्त्ररूपेण कारणत्वं तु साङ्ख्याः एव प्रकृतिकारणत्ववादिनः एव उपपादयन्ति अतः तन्त्रोक्तमेव प्रधानं तत्र कारणरूपम् उपपाद्यमानम् इति स्पष्टरूपेण ज्ञायते इति प्रबले पूर्वपक्षे प्राप्ते उच्यते राद्धान्तस्तु चमसवत् अविशेषात् तन्त्रसिद्धायाः प्रकृतेः ग्रहणं न तन्त्रसिद्धायाः प्रकृतेरत्र ग्रहणं जननविरहश्रवणमात्रेण तन्त्रसिद्धायाः प्रकृतेः प्रतीतिनियमाभावात् जननविरहश्रवणमात्रेण प्रकृते ही तंत्रसिद्धा प्रकृति ही इति यदि उच्यते तदानीं तत्र सा सृजमानाः स्वरूपाः इत्येवं रूपेण उपपादयति तत्र स्पष्टतया पश्यन्तु प्रकृतेः प्रतीति नियमाभावात् प्रकृतेः प्रतीतिः तत्र नियमितरूपेण वक्तुं न शक्यते कोऽयं नियमः तस्य प्रकृतेः कारणत्वोपपादने इति चेत् तस्मात् नाम प्रधानात् इमाः प्रजाः जायन्ते इत्येवं रूपेण उच्यते चेत् तदानीं वदति वक्तुं शक्यते बह्वीनां प्रजानां स्वरूपाणां सृष्टिः इति कुत्रापि नास्ति पश्यतु सृजमानाः इत्येवं रूपेण वदति स्वतन्त्ररूपेण सा एव एतेषां सृष्टिं करोति इत्येवं रूपेण उपपादनं नास्ति नाम एवं चेत् स्वतन्त्रसृष्टिः इति वक्तुं शक्यते तादृशस्वतन्त्रसृष्टि
प्रतीति नियमः तत्र नास्ति। यथा प्रकृतिः कर्त्री पुरुषस्तु पुष्करपलाशवं निर्लेपः इत्येवं रूपेण उपपादनवेलायां स्पष्टरूपेण तस्याः कर्तृत्वम् उपपाद्यते, तत्तादृशं कर्तृत्वम् अत्र कुत्रापि नोच्यते। सरूपाणां प्रजानां सर्जनं करोति इत्येवं रूपेण उपपादयति। तदपि सृजमाना इति अनुवर्तनसृष्टिः एव उच्यते। तत्र कारणत्वं तत्र उपपादनं तु न क्रियते। न यौगिकानां शब्दानां अर्थप्रकरणादिभिः विशेष्यव्यवस्थापकैः विना विशेषे वृत्तिनियमसम्भवः। सृजमानाः इत्येवं रूपेण वर्तते, अजा इत्येवं रूपेण वर्तते। न जायते इति अजा, न जायते इति अजा इति चेत् यौगिकः शब्दः अयम्। योगात् शब्दस्य योगात् एव तत्र अर्थः भवति, अतः अयं यौगिकः शब्दः। यौगिकानां शब्दानां विशेष्यव्यवस्थापकैः विना विशेषवृत्तिनियमः असम्भवः। तत्र कोऽपि विशेषः वर्तते चेत् तदानीमेव तत्तादृशम् अर्थतत्त्वं तद्वक्ति। अजा इति शब्दः अस्ति, अजा इति शब्दः यौगिकः शब्दः। न जायते इति अजा इत्येवं रूपेण उपपादयति। नाम कोऽर्थः? यस्य सृष्टिर्नास्ति इत्यर्थः, जनिर्नास्ति इत्यर्थः। तत्र जननविरहमात्रम् उच्यते, जननाभावः इत्येतावदेव उच्यते। यदि तत्र तेन शब्देन प्रकृतिः एव उच्यते तर्हि तदर्थं तत्र कश्चन विशेष्यवाचकः शब्दः भवेत्। नाम प्रधानं प्रकृतिः अजा इति वा प्रकृतिरियम् अजा इति वा इत्येवं रूपेण किमपि स्यात्। तादृशशब्दः अत्र कोऽपि नास्ति। अतः वदति सूत्रमे सूत्रे एव विशेषस्य अभावात् अविशेषात्। कथम् इति चेत् तत्कृते दृष्टान्तं वदति चमसवत् इति। पूर्वमीमांसकानां तत्र चमसः इति भवति। चमसः इति चेत् किं? दर्वीरूपेण विद्यमानम् इत्यर्थः। यद् तत्र विशेषः भवति चेत् तदानीं सः चमसः इत्येवं रूपेण अर्थः विभिन्नम् अर्थं वक्ति। यदि विशेषो नास्ति तर्हि चमसः इति चेत् यस्य कृते गर्तः भवति तत्तादृशः एव इत्येवं रूपेणैव गृह्यते। यदि चमसे विशेषः भवति तदानीं दर्वीचमसः इति स्यात्, अथवा सृक् चमसः इत्येवं रूपेण स्यात्, अथवा अन्यरूपः कश्चन चमसः इत्येवं रूपेण स्यात्। विशेषो अस्ति चेत् तदानीमेव विशेष्यं कमपि विशिष्टं चमसं वक्ति। विशेष्यवाचकशब्द अभावे चमस सामान्यमेव वक्ति खलु। तद्वत् अत्रापि अजा इत्येवं रूपेण अस्ति, जनिरहितरूपेण विद्यमानमेव वर्तते, जननविरहमात्रमेव अस्ति। कोऽपि विशेषशब्दः प्रकृतिम् उपपादयितुं वाचकः कश्चन शब्दविशेषः नास्ति। यदि स्यात् तर्हि वक्तुं शक्येत, तत्र तु नास्ति। अतः अजा इत्यनेन योऽपि कोऽपि जननविरहः अर्थविशेषः उपादातुम् अर्हः। अत्र विशिष्टरूपेण लोहितशुक्लकृष्णामित्यस्ति चेदपि अजा इत्यस्ति चेदपि अग्रे प्रकरणादिकं सर्वं वयम् आलोकयामः चेत् तत्तादृशः अजः एव उच्यते, ब्रह्मात्मकः अजविशेषः एव उच्यते इत्येवं रूपेण वक्तुं शक्यते। तत् अग्रे उपपादयति कथम् इति ज्योतिरुपक्रमात् इत्यादिना। तदेव वदति अत्र, पश्यन्तु यौगिकानां शब्दानाम् अर्थप्रकरणादिभिः विशेष्यव्यवस्थापकैर्विना
विशेष वृत्ति नियम संभव न नहीं तत्न्वय विशेष्यम किमपि वक्ति इत्येवं रूपेण वृत्तिः तस्य शब्दस्य इति चेत् तदानीं तत्र विशेष्यवाचकः शब्दः कश्चन स्यात् प्रकृतिः अजा इति वा अन्यत् किमपि स्यात् प्रधानम् अजा इत्येवं रूपेण वा किमपि स्यात् एवं तु नास्ति एवं जननविरहम् इत्येव अर्थः यौगिकः शब्दः न जायते इति अजा सः चेतनविशेषोऽपि भवति परमात्माऽपि भवति यस्य यस्य जनिर्नास्ति तत्सर्वं भवति आकाशमपि भवति यदि वेदान्तदृष्ट्या स्वीक्रियते तदानीम् आकाशं न भवति अन्यदृष्ट्या तु आकाशमपि भवति जननाभावात् कालः अपि भवति अतः जननविरहमात्रेण तत्र सः अर्थः इत्येवं रूपेण अङ्गीकर्तुं न शक्यते कश्चन विशेषवाचकः शब्दः तत्र स्यात् तेन एव अयं शब्दः तस्मिन् भवति वृत्तिम् आप्नोति इति वक्तुं शक्यते अतः स्पष्टेति विशेषे वृत्तिनियमसम्भवः न हि यौगिकानां शब्दानां केवल अर्थप्रकरणादिभिः न भवति न च अस्याः स्वातन्त्र्येण सृष्टिहेतुत्वम् इह प्रतीतम् पश्यन्तु एते तान्त्रिकाः प्रकृतेः स्वतन्त्रकारणमेव उपपादयन्ति नाम अन्याधीनं परमात्माधीनम् अन्तर्याम्यधीनं कारणत्वं तेन उपपादयन्ति तादृश अर्थतत्त्वं वक्तुं किमपि तत्र शब्दः नास्ति स्वरूपाः सृजमानाः इत्येवं रूपेण वर्तते अत्र अजायेषा स्वतन्त्ररूपेण स्वयमेव सर्वं जनयति इत्येवं रूपेण वक्तुं किमपि तत्र प्रयोगादिकं शब्दादिकं वा विशेष्यवाचकशब्दादिकं वा किमपि नास्ति अतः वदति तत्र स्वातन्त्र्येण सृष्टिहेतुत्वम् इह प्रकृतेः अजायाः न प्रतीतम् तर्हि किं प्रतीतं केवलं सृष्टिहेतुत्वं प्रतीतम् अपि तु सृष्टिहेतुत्वमात्रम् सृष्टिहेतुत्वम् इति चेत् तत् सृष्टिहेतुत्वम् अजायाः इत्युक्तत्वात् ब्रह्मात्मिकायाः अजायाः अपि भवितुमर्हति अतः अब्रह्मात्मिकायाः अजायाः एव सृष्टिहेतुत्वम् अत्र उच्यते इति वक्तुं न शक्यते तत् ब्रह्मात्मिकायाश्च न विरुद्धम् अत्र तु ब्रह्मात्मिकायाः एव शाखान्तरसिद्धायाः एतत् स्वरूपम् एतत् स्वरूप एतत् स्वरूपमन्त्रोदितायाः प्रत्यभिज्ञानात् सैवेति निश्चीयते नाम शाखान्तरे प्रकृतेः कारणत्वं ब्रह्मात्मिकायाः एव उक्तम् तदाधारेण तत् समानश्रुतिः एषा इति कृत्वा तदाधारेण तत्र अत्र ब्रह्मात्मिकायाः उपपादनं न कृतं चेदपि अन्यत्र परमात्माधीनायाः एव प्रकृतेः सृष्टेः उपपादनात् कुत्र गीतादिषु अष्टमा एषा प्रकृतिः अपि भगवदधीना एव सृष्टिं करोति इत्यादिरूपेण स्पष्टरूपेण अन्यत्र शाखान्तरादिषु उपपादनात् तदाधारेण अत्रापि उपपादनं ब्रह्मात्मिकायाः एव इति वक्तुं शक्यते शाखान्तरसिद्धायाः एव उक्तत्वात् अतः एतत् स्वरूपमन्त्रोदितायाः प्रत्यभिज्ञानात् सैव इति निश्चीयते नाम ब्रह्मात्मिका अजा एव अत्र उच्यते अब्रह्मात्मिका अजा अत्र उच्यते इति न वक्तुं शक्यते अतः निर्णयः एव अब्रह्मात्मिकायाः एव अत्र उपपादनं नास्ति अपि तु ब्रह्मात्मिकायाः एव अजायाः उपपादनम् इति निश्चीयते नायम् अजाशब्दः तन्त्रसिद्धप्रधानविषयः अजाशब्दः तन्त्रसिद्धप्रधानविषयः न अपि तु वेदान्तसिद्धप्रधानविषयः एव नाम ब्रह्मात्मिकप्रकृतेः एव कुतः अविशेषात् कथं चमसवत् चमसवत् अविशेषात्
यथा चमसः किम् यस्य अर्वाक् बिलः सः चमसः अर्वाक् अधस्तात् बिलो भवति स एव खलु चमसः बिलं नास्ति चेत् चमसः इति नोच्यते तदानीं तुडुप् इति उच्यते बिलं भवेत् तत् अर्वाक् भवेत् तदानीमेव उच्यते इत्यतः धारणसामर्थ्यं भवेत् बिलं भवति चेदेव तत् धारणसामर्थ्यं भवति यतः इति मन्त्रे चमससासनत्वयोगेन प्रवृत्तस्य चमसशब्दस्य शिरसि प्रवृत्तौ यथेदं तच्छिरः एष ह्यर्वाग्बिलश्चमसः इति वाक्यशेषे विशेषो दृश्यते यथेदं तच्छिरः एष ह्यर्वाग्बिलश्चमसः तत् अर्वाग्बिलश्चमसः इत्यस्ति चमसयुक्तेन शिरसः ग्रहणं कर्तव्यं चेत् तदानीं तत्र वाक्यं भवेत् किमिति यथेदं तच्छिरः तत् तस्य शिरः भवति चमसः इत्याकारकः कस्य चमसः यदस्ति साधनं तस्य कृते शिरोरूपेण भवति नाम प्रधानं भवति इत्यर्थः तदानीम् एतादृशस्य विशेषवाचकस्य तस्य शब्दस्य विद्यमानत्वात् अर्थावधारणं कर्तुं शक्यते यदि विशेष अर्थावधारणं नास्ति तदानीं किमुच्यते अर्वाग्बिलश्चमसः इत्येव गृह्यते अर्थः स्पष्टयति इति वाक्यशेषे विशेषो दृश्यते तथा अजामेकाम् इति अजाशब्दस्य तत्त्वसिद्धप्रदाने वित्तवृत्तौ विशेषाभावात् न तद्ग्रहणं न्याय्यं तत्र विशेषो दृश्यते अतः गृह्यते अत्र विशेषो न दृश्यते अतः न गृह्यते न गृहीतुं शक्यते तद्ग्रहणं न न्याय्यं किं ग्रहणं न न्याय्यम् अब्राह्मात्मकाजायाः एव अत्र उपपादनम् इत्येवं रूपेण ग्रहणं न्याय्यन्नास्ति तद्वाचकस्य कस्यापि विशेषस्य तत्र अभावात् यदि विशेषो अस्ति तर्हि गृहीतुं शक्यते विशेषाभावात् न ग्रहीतुं शक्यते तदानीं कोऽर्थः अब्रह्मात्मक अजा एव इति न ब्रह्मात्मक अजापि भवितुमर्हति एवञ्च कोऽर्थः अब्रह्मात्मक अजायामपि तत्र विरोधो नास्ति तर्हि अब्रह्मात्मक अजा इत्येव कथं ब्रह्मात्मक अजा एव इति कथं निर्णयः क्रियते तन्त्रसिद्धा न सिद्धान्तसिद्धापि न उभयमपि भवितुमर्हति खलु अन्यतरं साधनीयं खलु इति चेत् प्रकरणं तु इदं ब्रह्मात्मक अजायाः एव भवति अतः वेदान्तोदितरीत्या एव ग्रहणं कर्तव्यं तत् कथम् अस्ति तु ब्रह्मात्मिकायाः एव ग्रहणे विशेषः विशेषोऽस्ति ब्रह्मात्मिकायाः ग्रहणे कुत्र ज्योतिरुपक्रमातु तथा ह्यधीयत एके ज्योतिरुपक्रमा एव ज्योतिशब्देन ब्रह्म गृह्यते ब्रह्म उपक्रमः आरम्भः कारणं यस्या सा ज्योतिरुपक्रमा यद् यस् ब्रह्म यस्याः उपक्रमः कारणं सा ज्योतिरुपक्रमा तु शब्दः अवधारणे ज्योतिरुपक्रमा एव ब्रह्मोपक्रमा एव ब्रह्मकारणमेव ब्रह्मकारणिकैव एषा अजा तथा हि अधीयते एके ब्रह्मकारणिका एव एषा अजा कथम् एके शाखिनः वदन्ति पूर्वमपि उक्तं तत्त्वसिद्धायाः न भवति अन्यशाखायां शाखान्तरेषु उक्तायाः एव तद्ग्रहणं भवति कुत्र उच्यते तद्दर्शि यथारूपः अयम् अजायाः प्रतिपादको मन्त्रः तथारूपमेव मन्त्रं ब्रह्मात्मिकायाः तस्याः प्रतिपादकम् अधीयते एके शाखिनः अत्र अयम् अजायाः प्रतिपादको मन्त्रः अयं मन्त्रः अजायाः प्रतिपादको मन्त्रः यथारूप अजायाः प्रतिपादको मन्त्रः कथम् अन्यत्र शाखायाम् उक्तः यः अजारूपः वर्तते तस्यैव कथं तथारूपमेव मन्त्रं ब्रह्मात्मिकायाः तस्याः प्रतिपादकम् अन्ये शाखिनः अधीयते कुत्र अणोरणीयान् महतो महीयान्
आत्मा अस्य जन्तो निहितो गुहायां तमः क्रतुः पश्यति वीतशोकः धातु प्रसादान् महिमानमात्मनः इत्यादिना ब्रह्म प्रतिपाद्या अणोरणीयांसः महतो महीयांसः इति ब्रह्मतत्त्वमेव उपपाद्य एतस्मात् अणोरणीयरूपात् ब्रह्मतत्त्वात् महतो महीयस्त्वस्वरूपात् ब्रह्मतत्त्वात् किं भवति सप्त प्राणाः भवन्ति सप्तार्चिषः भवन्ति सप्त जिह्वाः भवन्ति न केवलं तावदेव ये इमे सप्त लोकाः भवन्ति भूर्भुवस्वर्मः इत्यादि उपर्युपरि सप्त लोकाः एवमेव अतल वितलादिरूपेण अधोधो सप्त लोकाः इमे सप्त लोकाः इति इदमः प्रत्यक्षगतम् पुरतः परिदृश्यमान इमे सप्त लोकाः अपि येषु चरन्ति येषु इति चेत् ब्रह्मात्मिक अजा वर्तते खलु तेष्वेव अणोरणीयानित्येवं रूपेण विद्यमानं परं ब्रह्म महतो महीयानित्येवं रूपेण विद्यमानं परं ब्रह्म वर्तते तेष्वेव चरन्ति नाम तदीयबलेनैव एते सप्त लोकाः चलन्ति सप्त अर्चिषः चलन्ति सप्त प्राणाः चलन्ति प्रभवन्ति एते गुहाशयाः निहिताः सप्त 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 इमे सप्त प्राणाः गुहाशयाः निहिताः परमात्मा एव गुहायाम् आशयरूपेण आश्रयरूपेण स्थानम् उपादाय विद्यमानस्सन् एव एतद् निखिलमपि सञ्चालयति इति स्पष्टरूपेण उपपादनात् अतः समुद्रागिरयश्च सर्वे अतः समुद्रागिरयश्च सर्वे अतः अणोरणीयस्तस्वरूपात् ब्रह्मतत्त्वात् एव महतो महीयत्वस्वरूपात् ब्रह्मतत्त्वादेव इमे गिरयः सर्वेऽपि गिरयः समुद्राः अपि चरन्ति इत्यादिना ब्रह्मणः उत्पन्नत्वेन गिरि समुद्र गुहादीनाञ्च सप्त प्राणानां सप्त जिह्वानां सप्त अर्चुषां यद् एवमेव सप्त सप्त लोकानाञ्च सर्वेषां सृष्टिः एतस्मादेव इति स्पष्टरूपेण उपपादयति परमपुरुषादेव इति परब्रह्मतत्त्वादेव इति तर्हि एतत् सर्वमपि प्रकृतिपरिणाममेव खलु किं सर्वं जगत्सर्वम् अर्चिषः लोकाः प्राणाः सर्वेपि तस्मादेव इत्येवं रूपेण स्पष्टरूपेण उपपादयति अतः तदेव कारणं तर्हि एषा अजा इति चेत् का अजा स्यात् अब्रह्मात्मिका अजा सर्वथा न भवति अब्रह्मात्मिका अजा चेत् जगतः सञ्चालनं नैव शक्यते कुतः सा अचेतना चेतनात्मकत्वम् अस्ति चेदेव सञ्चालनं शक्यं चेतनात्मकत्वं नास्ति चेत् सञ्चालनं न शक्यं यथा अस्माकं देहः यावत्पर्यन्तं चेतनः अन्तर्यामिरूपेण भवति तावत्पर्यन्तमेव एतस्य देहस्य सञ्चालनं शक्यं तदनन्तरम् अनेन चेतनेन तत् शक्यं न भवत्येव अतः भगवदात्मकत्वं ब्रह्मात्मकत्वं ब्रह्मणः उत्पन्नत्वेन ब्रह्मात्मकतया सर्वानुसन्धानविधानसमये सर्वमपि ब्रह्मात्मकमेव इत्येवं रूपेणैव सर्वविषयक अनुसन्धानं भवितव्यम् इत्याकारकसमये अयं मन्त्रः आगतः अजामेकां लोहितशुक्लकृष्णां बह्वी प्रजाः स्वरूपाः सृजमानाः स्वरूपाः इति तदानीम् एषा अजा का स्यात् ब्रह्मात्मिका एव अजा स्यात् अतः अजा शब्दः केनापि विशेषणेन युक्ता नास्ति अतः तन्त्रसिद्धां प्रकृतिं वक्ति इति वक्तुं न शक्यते प्रत्युत विशेषवाचकमन्त्राणामेव अत्र विद्यमानत्वात् परमपुरुषब्रह्मात्मकतन्त्रस्य ब्रह्मात्मकपरब्रह्मतत्त्वस्यैव अत्र उपपादनस्य प्रसङ्गस्य प्रकरणस्य
मंत्राणांच विद्यमानत्वात् विशेषस्य सत्वादपि हेतोः ज्योतिरूपक्रमा ज्योतिस्वरूप परब्रह्मकारणिका एव इमाः सर्वाः अपि इति उपक्रमादपि हेतोः उपपादनादपि हेतोः इति उपपादनादेव इति प्रतिपाद्यमाना ब्रह्मात्मिकैव अजा प्रत्यभिज्ञानात् नाम पूर्वतन मन्त्रैः तादृशस्यैव प्रत्यभिज्ञानात् अत्रापि ब्रह्मात्मिका एव उच्यते इति निश्चीयते अजात्वं ज्योतिरुपक्रमात्तं कथमुपपद्यते प्रश्नः पुनः ज्योतिरुपक्रमत्वेन रूपेण अत्र उच्यते इति कथमुपपद्यते इति चेत् उच्यते कल्पनोपदेशाच्च मध्वादिपद विरोधः कल्पनायाः उपदेशात् कल्पना नाम सृष्टिः सृष्टेः उपदेशात् सृष्टिरेव अत्र उपपादितः सृष्टिः कस्मात् परमपुरुषादित्युच्यते परमपुरुषकारणत्वमेव उक्तं चेत् प्रकृतिः अपि अन्यं सृजति चेत् परमपुरुषरूपकारण उपादाय एव सृजति यथा अहं किमपि सृजामि तर्हि मत्तः सृज्यमानं वस्तु सृष्टं भवति परन्तु अहं निमित्तरूपेण भवामि परन्तु अब्रह्मात्मकः अहं तु न तत् सृष्टुमर्हामि अतः तत् सृज्यमानं वस्तु अपि ब्रह्मात्मकं स्रष्टापि ब्रह्मात्मकः निखिलं जगदपि ब्रह्मात्मकमेव अतः अजायाः कारणत्वमुच्यते चेत् प्रकृतेः कारणत्वमुच्यते चेत् ब्रह्मात्मकप्रकृतेः एव अत्र कारणत्वमुच्यते इति स्पष्टरूपेण ज्ञायते अतः श्रुतौ यत्र क्वापि अजाशब्देन उच्यमाना प्रकृतिः ब्रह्मात्मिका एव प्रकृतिः न तु अब्रह्मात्मिका तत्त्वसिद्धा प्रकृतिः इति ज्ञायते तदेव स्पष्टयति कल्पनोपदेशाच्च कल्पना सृष्टिः तस्याः उपदेशाच्च उपदेशादपि हेतोः किमिति सूर्याचन्द्रमसौधाता यथा पूर्वमकल्पयत् धाता अयं सृष्टा यथा पूर्वं सूर्याचन्द्रमसौ अकल्पयत् सृष्टिमकरोत् पूर्वपूर्वकल्पानुगुणत्वेन रूपेणैव कल्पनादिकं सृष्ट्यादिकं करोति अस्मान् मायि तत्रापि वदति अस्मान् मायि सृजते विश्वमेतत् अस्मात् प्रकृतेः परस्तात् मायि मायया मायि सृजति मायि कः परमपुरुषः माया अस्मिन्नस्ति इति मायि मायि परमात्मा मायि परमात्मा अस्मात् सृजति प्रकृतेः परस्तात् सृजति विजत्कोर्तः प्रकृतावपि स्वयम् आत्मरूपेण विद्यमानस्सन् अन्तर्यामिरूपेण विद्यमानस्सन् नियमनादिकं कुर्वन् जगद्विस्तारं करोति इत्यर्थः इति हि सृष्टिः इह उपदिश्यते परमपुरुषादेव सृष्टिः उपदिश्यते प्रकृतेः परस्तात् प्रलयवेलायां एषा प्रकृतिः परमपुरुषाश्रया भवति कारणावस्थायां भवति कथं भवति अतिसूक्ष्मरूपापन्ना भवति तदानीमपि ब्रह्मात्मिका एव अब्रह्मात्मिका न भवति अतिसूक्ष्मावयवाः शक्तिरूपेण अवतिष्ठते तदवस्थाभिप्रायेण अस्याः अजात्वं तदवस्थायां सा शक्तिरूपेण भवति सूक्ष्मरूपेण भवति तस्य पुनः नाशः नास्ति नित्यरूपेण भवति अतः सा अजा इत्युच्यते सा अजा अब्रह्मात्मिका अजा न भवितुमर्हति ब्रह्मात्मिका एव अजा सृष्टिवेलायां पुनः तच्छरीरात् सृष्टिवेलायामपि तच्छरीरात् तत् प्रकृतिः प्रधानं विस्तारं प्राप्नोति ब्रह्मणः स्थूलावस्था जायते तदवस्था ज्योतिरुपक्रमा तदवस्था एव ज्योतिरुपक्रमा ब्रह्मोपक्रमा इति न कश्चिद् विरोधः दृष्टान्तं वदति मध्वादिवत्
मधु मध्वारिवत् यथा आदित्यस्य एकस्यैव कार्यावस्थायाम् असौ वा आदित्यो देव मधु इति। अतः वस्वादि रूपेण आदित्यस्यैव अवस्थान द्वादश आदित्य रूपेण भवति वस्वादि रूपेण इति। कः कारणावस्थः एव भवति आदित्यः एव एवं रूपेण भवति इति मधुविद्यायाम् उच्यते। मधुविद्यायां यथा वस्वादि भोग्यरूप रसाधारतया मधुत्वं सा मधु इति किमर्थम् उच्यते वस्वादि रसाधारत्वात् तस्यैव अथ तत ऊर्ध्वम् उदेत्य नैवोदेता नास्तमेते एकल एव मध्ये स्थाता इत्यादिना। सः एव आदित्यः ऊर्ध्वं गच्छति। यः उत्पन्नः आसीत् आदित्यः स एव ऊर्ध्वं गच्छति, अन्यः न भवति। तस्यैव भिन्नभिन्नस्वरूपेण भूत्वा ऊर्ध्वमुदेति, स एव अन्ततो गत्वा अस्तं गच्छति। सः एकः एव, तथापि वस्वादिरूपेण तस्य अनुभवः, रसाधारत्वेन रूपेण अनुभवः। यद् एक एव मध्ये स्थाता इत्यादिना नामरूपप्रहाणेन कारणावस्थायां सूक्ष्मस्य एकस्यैव, यद् सूक्ष्मः एक एव आदित्यः वस्वादिरूपेण विभिन्नरूपेण भवति। एवमेव एषः परमपुरुषः परंब्रह्म एकस्वरूपेण विद्यमानः कारणावस्थायां कार्यावस्थायां, यद् चित्रविचित्रजगद्रूपेण विस्तृतरूपेण विस्ताररूपेण अवतिष्ठते, प्रपञ्चरूपेण भवति। कारणावस्थायां सूक्ष्मस्य एकस्यैव अवस्थानं न विरुध्यते, एकस्यैव तस्य सूक्ष्मरूपेण अवस्थितस्य अजा इत्येवं रूपेण उच्यमानस्य भगवदात्मकस्यैव परमपुरुषस्यैव प्रकृतेः परमपुरुषात्मकस्यैव प्रकृतेः अत्र उपपादनम्। अतः अब्राह्मात्मिका अजायाः अत्र उपपादनं नास्त्येव। अतः तन्त्रसिद्धा अजातनमुच्यते, अपि तु वेदान्तोदिता ब्रह्मात्मिका एव अजातमुच्यते इति निश्चीयते इति। चमसवदविशेषात् ज्योतिरुपक्रमात् तथा ह्यधीयत एके कल्पनोपदेशाच्च मध्वादिपदविरोधः इति। सूत्रत्रयात्मकम् इदम् अधिकरणं सम्पूर्णम्। अग्रे संख्योपसंग्रहाधिकरणं तदग्रिमे वर्गे आलोकयामः।